सर्वमेव तेनाप्नोति सर्वं जयति यस्येवेन्द्रिये प्रतिष्ठति पूर्व संकल्पित प्रकारेण सूर्यग्रह गुरुग्रह राहुग्रह जपार्थं मदर्थं भवन्तः कुर्वन्तु। पूर्व संकल्पित प्रकारेण सूर्यग्रह गुरुग्रह राहुग्रह जपार्थं होमार्थं मदर्थं भवन्तः कुर्वन्तु। पूर्व संकल्पित प्रकारेण सूर्यग्रह गुरुग्रह राहुग्रह जपार्थं होमार्थं मदर्थं भवन्तः कुर्वन्तु। ओम पूर्व संकल्पित प्रकारेण मल्लीदेवसेन समेत सुब्रह्मण्येश्वर अभिषेकार्थं गुरुदत्तात्रेय चंद्रमौलीश्वर अभिषेकार्थं नमस्ते रत्नमण्यभूतोदशवे नमः नमस्ते तन्मदेवाभ्यां ते नमः यादेशस्य पदवासनं भवते नमः स्वाध्यायादयाय प्रपदयाय देवस्वातलोरघोराभागनाशनेन्द्रियागस्तुर्वाचन्द्रमयाय गिरिशन्दाभिलामिषेः कामिशङ्करचन्दहस्ते वर्षस्तवे शराङ्गिरत्नदाङ्ग्रमाय ते पुरसुन्दरिवो नमः प्रपञ्चधन्मनस्त्वं भयोरात्मयोग्यां नामपदये नमो नमो श्रीशने त्रिपुराय पुरुषानामपदये नमो नमः ईशमध्यान्मादित्यश्च नमो नमो नमः आनन्दानेभ्यः प्रदानेभ्यश्च नमो नमः आचक्षभ्यः नमो नमः विद्युभ्यश्च नमो नमः आशीनेभ्यश्च यानेभ्यश्च नमो नमः शुभभ्योजागरभ्यश्च नमो नमस्तिष्ठभ्यो नमो नमः सभाभ्यः सभापतिभ्यश्च नमो नमः श्वेभ्यो श्वपतिभ्यश्च नमः नमः व्याधिनेभ्यो विद्यन्तेभ्यश्च नमो नमः मोहदेभ्यश्च नमो नमः कुसेभ्यः रत्सवनेभ्यश्च नमो नमः व्रातेभ्यः व्रातृभ्यश्च नमो नमः गणेभ्यः गणपतिभ्यश्च नमो नमः विष्णवे प्रभुताय नमः भूताय प्रहिताय नमः शङ्करे नमस्ते शिवाय सुतम्बरे नमः सुत्याय रत्याय नमः खाद्याय रीत्याय नमः सूत्याय रस्याय नमः नाद्याय नमः सन्दाय नमः कोप्याय वर्ष्याय वर्ष्याय नमः मेघ्याय विद्युत्याय नमः नेत्र्याय दानव्याय नमः वाद्याय रेष्म्याय नमः वास्तव्याय नवास्तवाय नमः सोमाय रुद्राय नमः ताम्राय दारुणाय नमः शाय पुष्पदे नमः उग्राय भीमाय नमः हन्द्रेण हयसे नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः भवे नमः नमः स्कराय नमः शिवाय शिवदाय नमः तीर्थ्याय मूल्याय नमः पाद्याय जावान्याय नमः प्रतरणाय नोत्तरणाय नमः कार्याय दानाय पुष्टाय नमः तिरत्याय नमः वाक्याय जानवैरण्याय नमः ध्याय नमः योगाय नमः नमस्याय रुक्याय नमः तल्याय नमः कार्याय नमः परेष्ठाय नमः याय वेष्टाय नमः वागुद्याय रस्याय नमः सृष्ट्याय हरण्याय नमः याय क्षेत्रीराज प्रभरामहे वदनधान समृद्धवदे जगत्त्रयस्तमष्टंग्रामे प्रणानादाय सर्वक्षेत्राय भद्राय यद्वात्रे भोजनाय कामदक्षेत्राय विदाय देवतावद्रजाय प्रार्थिनाय दामदस्य पूजाय नमस्याय देदानो सात्रयोदरेव सम्मानते मात्रे ध्याये पुत्र्याये क्षेत्रीय शावनपादं सत्यस्य सप्ताहे देदोदे देसावास्ते ध्यानस्य रवये विस्मय सावेष्टं बोधे सावित्रे पुण्याय पूर्वार्गो
నమస్కారం చేసుకుందాం 3 సార్లు ప్రదక్షిణ చేయండి. యాని కాని పాపాని జన్మాన్ త్రగతాని జాతాని దాని వస్యంత ప్రదక్షిణం పదే పదే పాపోహం పాప కర్మాహం పాపాత్మా పాపం భవ రాహిమాన్ కమయా దేవాసనాయ పుత్రాన్ని దాసనం నాహిత్వే సన్మహాత్మాన్ కారణభావేన రక్ష రక్ష ఆత్మరక్ష నమస్కారాన్ సమర్పయామి.